एको एको देवो देवकी पुत्र एव एको मंडलस्य नामानि यानि कर्मवेद्यं तस्य देवस्य सेवा केयूरान् विभूषयति पुरुषम् न स्नानं न विलेपनं न कुसुमं नालंकृता मूर्धजाः स्वान्निका समलं करोति पुरुषं या संस्कृता भ्राजते क्षीयन्ते खलुभूषणानि सततम् वाग्भूषणं भूषणं विद्यानामनरस्य रूपमधिकम् प्रच्छन्नगुप्तं धनं विद्याभोगकरी यशसुखकरी विद्यागुरूणां गुरु विद्याबन्धुजनो विदेशगमने विद्यापरं दैवतं विद्याराजसुपूज्यते नैधनं विद्याविहीनं पशु